दर्शन विचारः प्रस्तूयते। सांख्य के सिद्धांत में वास्तविक दो तत्व माने जाते हैं, एक प्रकृति और एक पुरुष। पुरुष प्रधान है, प्रकृति उसके सहायक है। पुरुष का क्या मतलब? सत्वगुण तमसाम साम्यावस्था प्रकृति ही तस्य प्रधानतया पुरुषोपि परिगण्यते। अतएव सांख्यविदां विचारे कपिलस्य नितरां प्राधान्यं वर्तत एव। तेन हेतुना अयमपि जनः तदनुसारं कक्षीकृत्य प्रस्तूयते कोऽपि विचारः। प्रकृति एका प्रकृति ही अपरः पुरुषः। का नाम प्रकृति ही? सत्व रज तमसां साम्यावस्था प्रकृति ही उच्यते। तस्य प्रधानतया पुरुषः प्रधानतयैव परिगण्यते। तमधिकृत्य अयं खलु जनः तं विषयं विचारं कृत्वा अहं किञ्चित् प्रतिपादयामि। सांख्यः सर्वेषु दर्शनेषु सांख्यदर्शनस्य नितान्तं प्राधान्यं वर्तत एव इति समये खलु विद्वांसः जानन्ति वेत् निश्चितम्। अत्र नास्ति केषां विदुषां वैमत्यं सम्भवति। अथ च ये केचन महानुभावाः इदानीं वर्तन्ते तेषां सर्वेषां महानुभावानाम् अयमेव विचारः वजीवर्ति यत् सांख्यशास्त्रं तत्त्वात्मकं शास्त्रं। तत्त्वस्य विचारः सांख्यशास्त्रे नितरां भवति। का नाम प्रकृतिः? कस्य पुरुषः? प्रकृतिपदार्थस्य पुरुषपदार्थस्य च विचारः प्रस्तूयते कपिलेन। सांख्यशास्त्रस्य निर्माता भगवान् कपिलः। तस्य प्राधान्यं सर्वेषु दर्शनेषु वर्तत एवेति इति सर्वे विद्वांसः विदां कुर्वन्ति एवेति निश्चितम्। अतएव अयमपि जनः तमेव पक्षं स्वीकृत्य तमेव पक्षं लोचनगोचरीकृत्य किञ्चित् अहं प्रतिपादयितुं कामये। सांख्यशास्त्रं नितान्तं तत्त्वात्मकं वरीवर्ति। तत्त्वपदार्थस्य ज्ञानं सांख्यशास्त्रमन्तरा न हि केऽपि महता कर्तुं शक्नोति। अतः अयमपि जनः भवतां पुरतः समुपस्थाय सांख्यशास्त्र विचारम् अधिकृत्य सांख्यशास्त्रस्य विचारानुसारं लक्ष्यीकृत्य अहमपि प्रतिपादयामि यत् तत्त्वात्मकं शास्त्रं सांख्यं यस्य पदार्थस्य येषां पदार्थानां परिगणनया सांख्यविदां विचारे यद्भवति तदेव सांख्यशास्त्रम्। सर्वेषु दर्शनेषु सांख्यशास्त्रस्य प्राधान्यं। यावन्ति दर्शनानि सन्ति तेषु दर्शनेषु मध्ये सांख्यशास्त्रं नितरां समीचीनं, नितरां विचारणीयं, नितरां परिचिन्तनीयं। यावत् कालानन्तरा सांख्यशास्त्रस्य विचारं कर्तुं नैव शक्नोति कोऽपि महानुभावः तावत् कालपर्यन्तं तस्य अवगमनं न स्यात्। यावन्ति दर्शनानि तेषु सर्वेषु दर्शनेषु सांख्यशास्त्रस्य नितान्तं महत्त्वं, नितान्तं वैशिष्ट्यं वर्तत एव। श्रीमद्भागवतेऽपि सांख्यशास्त्रस्य विचारः भगवान् वेदव्यासेन कृतम्। अतएव तस्य यद् विचारं वरीवर्ति तमेव विचारं नितरां परिचिन्त्य अहमपि अयमपि जनः तं विचारं कर्तुं प्रस्तोतुम् अहं समुपस्थितोऽस्मि। अतएव सांख्यशास्त्रं नितान्तं सर्वदर्शन प्रधानं। सर्वदर्शनस्य
जावन्ति दर्शनानि न्याय वेदांत सांख्य मीमांसा योग वैशेषिकेषु एतेषु दर्शनेषु सर्वप्रथमं मूर्धन्यतया सांख्यशास्त्रं विचारं कर्तुं शक्नोति। अतएव सांख्यशास्त्रमन्तरा नहि कस्यापि दर्शनस्य विकासः सम्भवति इति सर्वैः विद्वद्भिः अयमेव पक्षः स्वीक्रियते। कथं तु संख्यया परिगण्यते यत् तत् सांख्यं न्याय वेदांत मीमांसा योग वैशेषिकेषु दर्शनेषु सांख्यशास्त्रं सर्वप्रथमं प्राधान्यतया विचारणीयतया विवेचनीयतया अस्यैव प्राधान्यं दृश्यते। अतः येषु दर्शनेषु सांख्यशास्त्रं नितरां समीचीनम् इति अस्माकं विचारपद्धतिः। यद्यपि समे खलु विद्वांसः एवं भूताः संतिष्ठन्ते यत् सर्वेषु दर्शनेषु प्रधानं सांख्यशास्त्रं। सांख्यशास्त्रस्य विचारः यावत्कालपर्यन्तं विद्वांसः नैव करिष्यति तावत्कालपर्यन्तं दर्शनस्य अवगमनं दर्शनशास्त्रस्य विचारणीयविषयं नैव ज्ञातुं शक्नुवन्ति केऽपि महानुभावाः। अतएव श्रीमद्भागवतेऽपि देवीभागवतेऽपि पुराणान्तरेऽपि सांख्यशास्त्रस्य महता आरोपेण महता विचारेण सर्वैः विद्वद्भिः अयमेव पक्षः स्वीकृतः इत्यहं जानामि। इति कृत्वा अस्मिन् काले अस्मिन् कलिकाले महता विदुषा सांख्यशास्त्रस्य घटाटोपेन विचारः कृतः। अतः तं विचारमन्तरा नहि कोऽपि विद्वान् कस्मिन्नपि शास्त्रे दर्शनशास्त्रे प्रौढत्वं समागन्तुं शक्नुयात्। तेन हेतुना अहमपि अयमेव पक्षः मयापि स्वीकृतः। तं पक्षं स्वीकृत्य अहं किञ्चित् प्रतिपादयामि यत् सांख्यशास्त्रं महत् समीचीनं कपिलेन प्रतिपादितं। श्रीमद्भागवतेऽपि कपिलस्य चर्चा वेदव्यासेन कृतं। देवी भागवतेऽपि वेदव्यासेन अयमेव पक्षः स्वीकृतः। तेन हेतुना अस्मिन् कलिकाले सांख्यशास्त्रस्य विकासः यावत्कालपर्यन्तं न स्यात् न तावत्कालपर्यन्तं केषां मनुष्याणां केषां पुरुषाणां कासां नारीणां समेषां महानुभावानां नैव विकासः सम्भवति। तेन हेतुना कथं केन प्रकारेण तस्य विकासः इति चर्चायां मयापि अयमेव पक्षः स्वीकृतः अयमेव विचारः स्वीकृतः। अतएव सांख्यशास्त्रं सर्वप्रथमम् अध्येतव्यम् अध्ययनं कारयितव्यम् इति कृत्वा सांख्यविदां महता आरोपेण महता विचारेण भगवता कपिलेन सः पक्षः स्वीकृतः इति। अतएव श्रीमद्भागवते देवी भागवतेऽपि अयमेव विचारः सर्वे विद्वांसः सर्वे विद्वद्भिः सर्वे महानुभावैः इदम् अयं पक्षः नितरां स्वान्तेन विचारेण परमार्थिकेन अयं पक्षः विचारणीयः कृतः इति मयापि प्रतिपाद्यते अयमेव पक्षः। अतएव सांख्यं संख्यया परिगण्यते इति सांख्यं कपिलेन भगवता कपिलेन श्रीमद्भागवतेऽपि प्रकृतिः कर्त्री पुरुषस्तु पुष्करपलाशवन्निर्लेपः। तत्र कर्त्री प्रकृतिः प्रकृतिः का नाम प्रकृतिः सत्वरजतमसां साम्यावस्था प्रकृतिः उच्यते। पुरुषस्तु आत्मा एव आत्मतत्त्वस्यैव प्राधान्यम् आत्मतत्त्वस्य परिगणना तत्र भवति। पुरुषः नित्यः अविनाशी वा अरे अयमात्मा इति वेदान्तेनापि कथ्यते। पुरुषः ज्ञानविशेषः प्रकृतिः कर्त्री भवति पुरुषस्तु चेतना किन्तु निर्लेपः
इत्यादि पक्षं स्वीकृत्य भगवता वेदव्यासेन श्रीमद्भागवते अयं विचारः प्रस्तुतः। तेन हेतुना इदानीन्तनलोके अस्याम् अवस्थायां सांख्यविचारमन्तरा नैकस्यापि आत्मतत्त्वज्ञानम् आत्मतत्त्वविकासस्य पारमार्थिकचिन्तनस्य विकासः नैव सम्भवति। तेन कारणेन तेन महता विचार प्रस्तुतेन भगवान् वेदव्यासः कपिलस्य सम्यक्तया विचारणीयविषयः तत्र प्रतिपादितः। ततः तेन अस्मिन् कलिकाले महता समये यदि सांख्यविचारमनुसृत्य कार्यं नैव करिष्यन्ति महानुभावाः तदनन्तरं तस्य कदापि कस्याप्यवस्थायां विकासः नैव भवितुमर्हति। अतएव मया इत्थं प्रतिपाद्यते अस्मिन् कलिकाले अस्मिन् विकराल समये सांख्यपक्षम् अवलम्ब्य यदि कार्यं कर्तुं शक्नुवन्ति महानुभावाः तेन हेतुना तत्र सांख्यविदां विचारे सर्वेषां महानुभावानां ज्ञानं सर्वेषां महानुभावानां विकासमार्गम् अवश्यमेव सफलतया स्यादेवेति निश्चप्रचम्। तेन हेतुना श्रीमद्भागवते सांख्यविदां विचारस्य भगवतः कपिलस्य प्रकृतेः क्रियमाणानां तस्य विकासः नितरां सांख्यविचारे मुक्तावल्यामपि अयमेव विचार प्रस्तुति कृतः। तमेव पक्षं स्वीकृत्य अहम् अत्र अस्यां प्रकरणे अस्यां विचारसरणीयाम् अयं पक्षः मया समुद्घाटितः। तेन विचारेण इदानीं यदि मानवानां विकासः यदि कोऽपि जनः कर्तुमिच्छति तदनन्तरमेव सांख्यविदां विचारः अवश्यमेव श्रोतव्यः, अवश्यमेव स्वीकरणीयः, अवश्यमेव विचारणीयः। अतएव प्रकृतिः कर्त्री पुरुषस्तु पुष्करफलाशवनिर्लेप इति भगवता श्रीकृष्णेनापि मुक्तावल्यां प्रतिपादितः।